शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तयै। अनन्तनामधेयाय सर्वाकारविधायने समस्तमन्त्रवाक्याय विश्वैकपतये नमः। श्रीशुक उवाच। महादेव महादेव देवदेव महेश्वर, दत्तात्रेयस्तवं दिव्यं श्रोतुमिच्छाम्यहं प्रभो। तदस्य वद माहात्म्यं देवदेव दयानिधे। दत्तात् परतरं नास्ति पुरा व्यासेन कीर्तितं। जगद्गुरुर्जगन्नाथो गीयते नारदादिभिः। तत्सर्वं ब्रूहि मे देव करुणाकर शङ्कर। श्रीमहादेव उवाच। शृणु दिव्यं व्यासपुत्रा गुह्याद् गुह्यतरं महत्। यस्य स्मरणमात्रेण मुच्यते सर्वबन्धनात्। दत्तं सनातनं ब्रह्मा निर्विकारं निरञ्जनम् आदिदेवं निराकारं व्यक्तं गुणविवर्जितं नामरूपक्रियातीतं निस्सङ्गं देववन्दितं नारायणं शिवं शुद्धं दृश्यदर्शनवन्दितं परेशं पार्वतीकान्तं रमाधीशं दिगम्बरं निर्मलो नित्यतृप्तात्मा नित्यानन्दो महेश्वरः ब्रह्मविष्णुशिवः साक्षात् गोविन्दो गतिदायकः पीताम्बरधरो देवो माधवसुरसेवितः मृत्युञ्जयो महारुद्रः कार्तवीर्यवरप्रदम् ओमिच्चैकाक्षरं बीजं क्षराक्षरपदं हरिं गया काशी कुरुक्षेत्रं प्रयागं बदरिकाश्रमम् एतत्सर्वं कृतं तेन दत्त इत्यक्षरं द्वयं गोमती जाह्नवी भीमा गण्डकी च सरस्वती एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयं सरयू तुङ्गभद्रा च यमुना जलवाहिनी एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयं ताम्रपर्णी प्रणीता च गौतमी तापनाशिनी एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयं नर्मदा सिन्धु कावेरी कृष्णवेणी तथैव च एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अवन्ती द्वारका माया मल्लिनाथस्य दर्शनम् एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अयोध्या मधुरा काञ्ची रेणुका सेतुबन्धनम् एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् द्वादशज्योतिर्लिङ्गानि वाराहे पुष्करे तथा एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् ज्वालामुखी हिङ्गुला च सप्तशृङ्गस्तथैव च एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अहोबिलं त्रिपदगां गङ्गा सागरमेव च एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् करवीरमहास्थानं रङ्गनाथं तथैव च एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् एकादशी व्रतं चैव अष्टाङ्गं योगसाधनम् एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् शाकाम्भरी च मूकाम्बा कार्तीकस्वामिदर्शनम् एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् व्रतं निष्ठा तपोदानं सामगानं तथैव च एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् मुक्तिक्षेत्रं च कामाक्षी तुलजा सिद्धिदेवता एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अन्नहोमादिकं दानं मेदिन्याश्च गजो वृषः एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् माघकार्तीकयो स्नानं सन्न्यासं ब्रह्मचर्यकम् एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि माता पितृप्रपोषणम् एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अमितं पोषणं पुण्यम् उपकारं तथैव च एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् जगन्नाथं च गोकर्णं पाण्डुरङ्गं तथैव च एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् सर्वदेव नमस्कारः सर्वे यज्ञा प्रकीर्तिताः एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् शास्त्रं षट्कं पुराणानि अष्टाव्याकरणानि च एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् सावित्री प्रणवं जप्त्वा चतुर्वेदांश्च पारगाः एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् कन्यादानानि पुण्यानि वानप्रस्थस्य पोषणम् एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् वापीकूपतटाकानि काननारोहणानि च एतत्सर्वं कृतं तेन दत्त इत्यक्षरद्वयम्। अश्वत्थं तुलसीधात्रीं सेवति यो नरः सदा। एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयं। शिवं विष्णुं गणेशं च शक्तिसूर्यं च पूजनम्। एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयं। गोहत्यादिसहस्राणि ब्रह्महत्यास्तथैव च। प्रायश्चित्तं कृतं तेन दत्त इत्यक्षरद्वयं। स्वर्णस्तेयं सुरापानं मातुर्गमनकिल्बिषं मुच्यते सर्वपापेभ्यो दत्त इत्यक्षरद्वयं। स्त्रीहत्यादिकृतं पापं बालहत्यास्तथैव च मुच्यते सर्वपापेभ्यो दत्त इत्यक्षरद्वयं। प्रायश्चित्तं कृतं तेन सर्वपापप्रणाशनं। ब्रह्मत्वं लभते ज्ञानं दत्त इत्यक्षरद्वयं। कलिदोषविनाशार्थं जपदेकाग्रमानसः श्रीगुरुं परमानन्दं दत्त इत्यक्षरद्वयं। दत्त दत्त इदं वाक्यं तारकं सर्वदेहिनं श्रद्धायुक्तो जपेन्नित्यं दत्त इत्यक्षरद्वयं। केशवं माधवं विष्णुं गोविन्दं गोपतिं हरिं गुरूणां पठ्यते नित्यं तत्सर्वं च सुभावहं। निरञ्जनं निराकारं देवदेवं जनार्दनं मया मुक्तं जपे नित्यं पावनं सर्वदेहिनाम्। आदिनाथं सुरश्रेष्ठं कृष्णं श्यामं जगद्गुरुं सिद्धराजं गुणातीतं रामं राजीवलोचनं नारायणं परब्रह्म लक्ष्मीकान्तं परात्परम् अप्रमेयं सुरानन्दं नमो दत्तं दिगम्बरं। योगिराजो त्रिवरदः सुराध्यक्षो गुणान्तकः अनसूयात्मजो देवो देवतागतिदायकः। गोपनीयः प्रयत्नेन अयं सुरमुनीश्वरैः समस्तर्षिभिः सर्वे भक्त्या स्तुत्वा महात्मभिः। नारदेन सुरेन्द्रेण सनकाद्यै महात्मभिः गौतमेन च गार्गेण व्यासेन कपिलेन च वासुदेवेन दक्षेण अत्रिभार्गवमुद्गलैः वसिष्ठः प्रमुखैः सर्वे गीयते सर्वमादरात्। विनायकेन रुद्रेण स्वामिना कार्तिकेन च मार्कण्डेयेन धौम्येन कीर्तितं स्तवमुत्तमम्। मारीच्यादिमुनीन्द्रश्च सुखकर्दमसत्तमैः अङ्गिराकृतपौलस्त्या भृगुकश्यपजयमनि गुरोस्तवमधीयानो विजयी सर्वदा भवेत्। गुरोः सायुज्यमाप्नोति गुरोर्नाम पठेद्बुधः। गुरोः परतरं नास्ति सत्यं सत्यं न संशयः। गुरोः पादोदकं पीत्वा गुरोर्नाम सदा जपेत्। तेऽपि सन्न्यासिनो ज्ञेया इतरे वेषधारिणः। गङ्गाद्याः सर्वे गुरुपादाम्बुजं सदा। गुरुस्तवं न जानाति गुरुनाम मुखेन हि पशुतुल्यं विजानीयात् सत्यं सत्यं महामुने। इदं स्तोत्रं महादिव्यं स्तवराजं मनोहरं पठनाश्रवणाध्यानात् सर्वान् कामानवाप्नुयात्। इति श्रीरुद्रयामले सुख ईश्वरसंवादे श्रीदत्तात्रेयस्तवराजस्तोत्रम्।